यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्नन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदर्गायन्ति यं सामगा ध्यानावस्थित तद्गतेन मनसात् पश्यन्ति यं योगिनो यस्सन्तं न विदुसुरासुरगणाः देवाय तस्मै नमः। श्रीमच्चन्दनचर्चितोज्ज्वलबभू शुक्लाम्बरां मल्लिकां मालालङ्कृतकुण्डलप्रबिलसन्मुक्तावली शोभिता सर्वज्ञाननिदानपुस्तकधरा रुद्राक्षमालाधरा वाग्देवी वदना मुझे वसतु मे त्रैलोक्यमाता चिरं। मुखं करोति वाचालं पङ्कुं लङ्घयते गिरं यत्कृपा तमहं वन्दे परमानन्दमाधवम्। नमो भागवते तस्मै व्यासायामिति तेजसे यस्य प्रदास्य दास्यामि नारायण कथमिमां। नारायण नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं तथा ततो जयमुदीरयेत्। स्वस्थानी माता की जय हो।